पुनातुना पुनन्तु मादेव जनाः पुनन्तु मनबोधिया पुनन्तु विश्व आयवः जातवेद पवित्रवत् पवित्रेण पुनाहिमा शुक्रेण देवदीज्यत् अग्ने कृत्वा कृतो गुण्डनो यत्ते पवित्रमर्चुषि अग्ने विदितमन्तर ब्रह्मतेन पुनीमहे उभाभ्याम् देवसवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनति देव्यागात् यस्यै वह्वीस्तनवो वेदपृष्ठाः तया वदन्तस्सधमाद्येषु वयग्स्यामपतयोरयीणां वैश्वानरो रश्मिभिर्मा पुनात् वातप्राणेने शिरोमयो भूः द्यावा पृथिवी पयसापयोभिः ततावरी यज्ञये मा पुनीतां बृहद्भिः सवितस्त्रुभिः परजिष्ठैर्देवमन्वभिः अग्ने दक्षैः पुनाहिमां येन देवा अपुनत येनापो दिव्यङ्गसः तेन दिव्येन ब्रह्मणा इदं ब्रह्म पुनीमहे यः पावमानीरध्येति ऋषिभिः संभृतगुं रसं सर्वगुं सपूतमश्नाति स्वधितं मातरिस्वनां पावमानीर्यो अध्येति संभृतं सर्पिर्मधूदकं पावमाने स्वस्त्येनैः सुदुघ्राहि पयस्वतीः ऋषिभिः संभृतो रसः ब्राह्मणे त्वमृतगं हितं पावमानेर्दिशन्तु नः इमल्लोकमधो अमुं कामान् समर्थयन्तु नः देवीर्देवैः समाभृताः पावमाने स्वस्त्येनैः सुदुघ्राहि घृतश्च्युतः ऋषिभिः संभृतो रसः ब्राह्मणे त्वमृतगं हितं येन देवा पवित्रेण आत्मानं पुनते सदा तेन सहस्रधारेण पावमान्यप्रणन्तु मा प्राजापत्यं पवित्रं सुतोद्यामगुं हिरण्मयं तेन ब्रह्मविडो वयं पूतं ब्रह्म पुनीमहे सोमस्वस्त्यावरुणः समीक्ष्या इमो राजा प्रवृणाभिपुनादुमा जातवेदमूर्जेन च पुनातु भूर्भुवस्सुवः तच्छञ्जोरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जगातु भेटजं शन्नो अस्तु द्विपदे सञ्चतुष्पदे ॐ शान्तिः शान्तिः शान्तिः। सन्नो देवीर्भिष्टाजापो भवन्तु पीतजे सञ्जोरभिश्रावन्तु नः ॐ गायत्री सप्ताः पारयन्तु विश्वा रूपाणि विभ्रातः वाचस्पतिर्बलातेषां तन्वो अद्य दधातु मे नरेहि वाचस्पते देवेन मनासातः ओत्पते निरामयमय्येवास्तमयस्ततं इहेवाभिविता नोभे आत्मीये वद्यजाः वाचस्पतिर्नियच्छतु मय्येवास्तमयस्तृतं रूपास्मान् वाचस्पतिर्पयतां संसृतेनागमे महिमा श्रुतेन विराजिति विघ्नोत्तरस्य पितरम् ॐ अज्जन्नशत्रून् प्रत्येत विद्वान् प्राजदहन्नभिषस्य मरातिं सेनां मोहेतुपरेषां निरहस्तां गृणवज्जातवेदाः पूजमुद्रामारद ईदृशे स्थाभिप्रेता मृणततः त्वम् अमेवो नाधिता इमे अग्नित्येषां दूतविद्वान् अमित्रसेनां मघवन्नस्पन् शत्रो यते मभीं वन्दानि
वस्त्रवस्त्रहन्नग्निश्चादहतं प्रतीं ततोद इन्द्रप्रवता हरिभ्यां पदे वज्रप्रवृणन्नेतु शत्रून् प्रतीजो अनोजपराजो विश्वक्सत्यं क्रोणिः चित्तमेषाम् इन्द्रसेनां मोहय इन्द्रसेनां मोहयतु मरुतोऽग्निन्तोजासां चक्षुं जज्ञिरादत्तां पुनारेतु पराजिताम् अग्निर्नो दोतप्रत्येतो विद्वान् प्रातदहन् नभिजस्तिमरातिं चित्तानि मोहयतु परेषां निरहस्तां शृण्वज्जातवेदाः अयमग्निरामो मोहद्यानि चित्तानि वोहुतिं विवोधमत्वकासप्रवोधमत सर्पताः सर्पताः इन्द्राचित्तानि मोहयन् नर्वाङ्गाकूच्चाचरम् अग्नेर्वातस्यध्राज्जातान् विरोचो विनाशयाम् या आगोदय एषामताथो चित्तानि उच्यताम् अथो एतद्देषां हृदते एषां परनिर्जाहि अमेषां चित्तानि प्रतिमोहयन्ति ग्रहाणाङ्गान्यप्रे परेहि अभिप्रेह निर्दाह वृक्षशोकैर्ग्राह्यामित्रां तमासा विद्य शत्रून् असोयासेना आमोदः परेणामस्मानेत्यभ्यो जासा वर्धामानां तां विद्यतमसापो वृते निजते एषा भञ्जो अन्यन्न जानाते अग्निर्नो जोतप्रत्येतो विद्वान् प्रातदः नभिजस्तिमरातिं चित्तानि मोहेन परेषां निरहस्तां शृण्वज्जातवेदाः अयमग्निरामो मोहद्यानि चित्तानि वोहति वोधमत्वकासप्रवोधमतसर्पताः इन्द्राचित्तानि मोहयन् नर्वाङ्गाकूच्चाचरम् अग्नेर्वातश्चद्राज्जातान् विरोचो विनाशयाम् या गोदय एतामताथो चित्तानि मोहयाम् या गोदय एतामताथो चित्तानि मुच्यताम् अथो एतद्देषां हृदते एषां परिनिर्जाहि अमेषां चित्तानि प्रतिमोहयन्ति गृहाणाङ्गान्यपरे परेः अभिप्रेह निर्दाह हृत्सुशोकैर्ग्राह्यामित्रां तमासा विद्य शत्रून् असोयासेना आमृतः परेणामस्मानेत्यभ्यो जासा स्पर्धामानां तां विद्यतमसापो व्रतेन यथैषामन्यो अन्यन्न जानात् अचिकृतत्सपा इह भूवदग्नेव्या च स्वरोदासि उरुचि इन्द्रिन्द्रित्वा मरुतो विस्तवेदसा आमुन्नाय नमादा रातः ऊयं दूरे चित्सन्तामनुषास इन्द्रमात्स्यावयन्तु सख्याय विप्रं यद्गायत्रीं बृहति मर्कमस्मे सौत्रामण्या दधूषन्त देवाः अभ्यस्त्वा राजा वरुणाप्येतसमस्ताप्येतपर्वातेभ्यः इन्द्रस्त्वाप्येतभ्य आभ्यस्येनो भूत्वा विश आपातेमाः सेनो हव्यन्नायत्वा परस्मादन्यक्षेत्रे अपारुद्धं चरन्तम् अश्विना पन्थां कृणतां सकन्ता इवं सा जाता विदम्बीसध्वं वयन्तत्वा प्रतिजना प्रतिमित्रा आवृषताम् इन्द्राग्ने विश्वे देवास्ते विशिक्षेम मदीधरन् यस्ते हवं विवदत्स जातो यस्य निश्चाः अपाञ्चतं कृत्वा क्षेममिहावागमयाम् आत्वागन् राष्ट्रं तः वर्चसो देहि प्राङ्गिसां पतिरेकराट्पं विराज सर्वास्त्वा राजन् प्रतिशोपयन्तोपसद्यो नमस्यो भवेह त्वां विशो वृणतान् राज्याय स्वामिमा प्रेषपञ्चा देवीः वर्ष्मण्डास्तस्य कुगतिश्रेष्व ततो न उग्र विभाज वसूनीम् अच्छत्वायन्त अभिनस्त जाता अग्निर्दूतम् आजरसञ्चारातै जाया पुत्रास्तमनासो भवन्तु बहुं बलिं प्रदीपस्यासा उग्रः अश्विनात्वाग्रे मित्रावरो नोभाविश्वे देव मरुतस्त्वाह्वयन्तु अथापनो वसुतेयाय वसूनीम् आप्तद्रव परमस्या परावतस्य वेदेद्याव पृथिवीम् उभेस्ताम् तदयन् राजा वरुणस्तथा आह सत्त्वायमः पत्स उपेदमेहि इन्द्रेन्द्रमनुष्या परेहि संचिज्ञास्थावरुणैः संविधानः पथ्या रेवतेर्बोधाविरूपाः सर्वाः सङ्गत्या वरीयस्ते अक्रण्य तास्त्वा सर्वाः संविधानाक्वायन्तु दशमे मुग्रस्सुमना आवसेहा आयमागन् पर्णमनिर्बले बलेन प्रवृणन् सपत्नान्
ओजो देवानां वय ओटाधीनां वर्चासामाजन्वत्वप्रायावन् मयि क्षत्रं वर्णमणे मये धारयताद्रयम् अहं राष्ट्रस्याभिवर्गे निजो भूयासमुत्तमः इयं नीदधुर्वनस्पतो गुच्यं देवा प्रियं मणिं तमस्मभ्यं सहायोटा देवा दादतु भर्तावे सोमस्य पर्णस्सः उग्रमागन्निन्द्रेण दत्तवरुणेन शिष्टः तं प्रेयासं बहुरोचामानो दीर्घायुत्वाय शतशारदाय आमरक्षत्पर्णमणिर्मच्चारिष्टतादये यदाहमुत्तरोऽसान्यर्यं न उत संविदाः एधीवा नोरधकाराः कर्मा राजे मानीषिणाः उपस्तीन् पर्णमक्तुं तुं सर्वान् गृह्णभितो जनान् पर्णोषधनोपानस्तयो निर्वीरो वीरेण मया संवत्सरस्य तेजसा तेन बध्नामि त्वामणे ये राजा नो राजकृतश्रूताग्रामण्यश्च ये उपस्तीन् पर्णमक्तुं तुं सर्वान् गृह्णभितो जनान् पर्णोषधनोपानस्तयो निर्वीरो वीरेण मया संवत्सरस्य तेजसा तेन बध्नामि त्वामणे पुमान् पुंसः परिजातो स्वत्तक्षाधिराजधि सहन्तु शत्रून्मामकान्यानहन्वेष्मि ये च मां यस्सतानस्वत्थनश्रोणीः शत्रून्वै बाधतो धातः इन्द्रेण रुद्रघ्नमेति पुत्रेण वरुणेन च धा स्वत्थनिरभाणोऽन्तर्माहत्यर्णवे एवातान् सर्वान् निर्भङ्धि यानहन्वेष्मि ये च मां यस्सहामानस्य राजदातः न एवर्णवः तेनास्तत्त्वया वयं समत्नान् सैषीमहि सिनात्वेनान्निरुणोजन्मृत्योपासेन मोक्षैः अश्वत्थचत्रोन्मामकान्यानहन्वेष्मि ये च मां तथा अस्वत्थमानस्पत्यानारोहन् कुरुनिषेधारान् एवामे शत्रोर्मूर्धानं विश्वग्भिन्दिदास्तुजा ते धराञ्च प्रप्लावन्तान् छिन्नानोरेव बन्धानात् न वै प्राणुत्तानां पुनारस्ति निवर्तानं प्रैणान्नदेमनासा प्रचित्तेनोद ब्रह्माणां प्रैणान् वृक्षस्यशाखाया स्वत्थस्यानुदामहे हरिणस्यारगुष्यदोधि तीर्षणे भेषजं सक्षे त्रियं विषाणाया विडोचीनामनिन सतु अणत्वा हरिणोरुटाः बद्धुचतुर्भिरक्रमेत् विषाणे विश्यागुष्पदन्दिदस्य क्षेत्रियं हृदि अतो यदा वरोचाते चतुष्पक्षमिवच्छदिः तेन ते सर्वं क्षेत्रियमङ्गेभ्यो नाशयामसि अमूये दिविसुभगे विदुतो नाम ताराके उक्षे त्रयस्यावञ्चितावधमं वासामुत्तमम् आपयिद्वावो भेषजीरापो अमेव जातानीः आपो विश्वस्य भेषजीस्तास्त्वा मुञ्जन्तु क्षेत्रियात् यदा आसुते क्रियमाणायाः क्षेत्रियं त्वा आव्यानसे वेदाहं तस्या भेषजं क्षेत्रियं न आश्रयामि त्वद् अपवासे नक्षत्राणामुपवासपशता आमताम् श्रियाभिः तथात्मभ्यं वरुणो वैरग्निर्बृहद्राष्टं तं भेष्यं दधातु धाता राजस्सा विजेन्दोषन्तां प्रजापातर्निधिपातर्णो अग्निः द्रष्टा विष्णुप्रजया सम्राणो यजामानाय द्रवेणं दधातु आयातमित्रादविकल्पामानसं वेशयन् पृथिवीमुश्रियाभिः अथात्मभ्यं वरुणो वायुरग्निर्बृहद्राष्टं तं वेश्यं दधातु धाता राजस्सा वितेन्दोषन्तां प्रजापातर धाता राजस्सा वितेन्दोषन्तामिन्द्रस्तुष्टा प्रतिहर्यन्तमेव चाह युवे देवी मदीतिं सूरापुत्रां जातानां मध्यमे स्थाय धातानि युवे सोमं त्रिविदारण्यमोभिर्विश्वानादित्याम् अहमुत्तरत्वे अयमग्निर्दीदाय दीर्घमेव जातैरुद्धो प्रातिब्रुवद्भिः इहेदाधनपरोगामाथेर्यो गोपाः पुष्टपतिर्वाजातु अस्मै कामायोपकामनिर्विश्वे एवो देवा उपसंयन्तु संवोमनां दृतं समाकूतीर्णमामसि अमीये विव्रातास्तनतान् वस्तन्नामयामसि अहं गृह्णामि मनासा मनां सममाचित्तमनो चित्तेभिरेताम्
मम वसेषु हृदायान् वक्रुणामि मम यातमनो वर्त्मान एता ओते मनोवर्त्मान एत कर्तवस्य विधवस्य पिता पृथिवी माता यथा अभिचक्रते एवास्तथा पाकृणता पुनः अश्लेष्माणो आधारयन् तथा तन्मनो न कृतं ऋणामि वध्रविष्कन्धं मृगालं तदा वर्तन्ति वेधसाः स्रवस्यं दुष्मं गाभवं भद्रं कृण्वन्तु बन्धुराः येन स्रवस्य वश्चराद देवा एवासुरमाजिजा सुनाङ्कपरि वदोषाणो बन्धुराका भवस्या च दुष्टे हित्वा वक्ष्यामि दोष इच्छामि का भवम् उदासवोरथा इव सपथेभिस्सरिष्यथाम् एकाशतं विष्कन्धानविष्ठिता पृथिवीमनु तेषां त्वामग्र उज्जाहृर्मणिं विष्कन्धदूषाणं प्रथमाहंयो वा ददाधेनदा भवद्यमे स्थानपयस्वती दुरामुत्तारामुत्तरां समाम् स्थानपयस्वती दुरामुत्तारामुत्तरां समाम् यान् देवा प्राजनन्दरात्रिं धेनमुपायति संवत्सरस्य यावत्ते सानो अस्तु सुमङ्गली संवत्सरस्य प्रतिमां यान् वारात्युपास्माहे तान आयुष्मदीं प्रजान्दायस्फोटेन संसृजाम् ततोऽन्याजुरुपदेन कुमारतः आयनान् समाः संवत्सरान् मादान् भूतस्तपतायेते प्रथमा हव्यो वा ददाधेनुना भवद्यमे सानपयस्वतीदुः उत्तारामुत्तरां समाम् यां देवा प्राजनन्दरात्रिं धेनुमुपायति संवत्सरस्य यावत्ते सानो अस्तु सुमङ्गली संवत्सरस्य प्रतिमां यान्त्वारात्युपास्महे तारायुष्पदीं प्रजां दायस्फोटेन संसृजाम् यमेव दाया प्राथमा व्योच्छादास्पदा राजजरति प्रविष्ट महान्तो अस्यां महिमानो अन्तर्वधूर्तिगायम् न भगज्जनित्रीं वानस्पत्याग्रावानो गोटामुखिवः विष्णुन्वन्तपरिवत्सरेणम् एकाश्चेदप्रजस्वीरा वयं स्याम पतायोरयीणाम् इडायास्पदं भगवत्सरे नृपञ्जाता वेदप्रदे हव्याग्रोभायाम् ये ग्राम्या पदवो विस्तरो भाग्येडां सप्तानां वैरन्तीरस्तु आमा पुष्टे च पोषे जरात्रे देवानां समदोस्यामाम् पूर्णादर्वेपरावतसु पूर्णावनरापाताम् सर्वान् यज्ञान् सम्मुञ्चते नमोर्जन्नाभाराम् आयमागन् संवत्सरपतिरेकाष्टके तवाम् तान आयुष्मदीं प्रजां दायस्फोटेन संसृजाम् ऋतून्याजऋतुपतेनार्तवानुतः आयनान् समाः संवत्सरान् मासान् भूतस्य पताये इदे इडायाजुःपातो वयं देवान् घृतमाता इदे गृहानलभ्यतो वयं संवेसेमोपगो मातः एकाष्टकातपासा तप्यमानाजजानगर्भं महिमानमिन्द्रं तेन देवाव्यासहन्त शत्रून् हन्तादस्योन मभवच्छचीपतेः इन्द्रापुत्रे सोमापुत्रे दिहितासि प्रजापातेः कामानस्माकं पूरय प्रतिगृह्णाहि नो हविः पञ्चामित्वा हविषा देवानायगमग्नाद यक्ष्मादुतराज यक्ष्मात् ग्राहिर्जग्राहेद्येतते नन्दस्या इन्द्राग्नि प्रमो मुक्तमेनं यदि क्षिता यदि वापरे एतो यदि मृत्योरन्तगन्ने एत एव तमाहारामि निरुरोधेरपस्थातस्पार्समेनं शतशारदाय हविषामेणम् इन्द्रो यथेनं शरदो न जात्यविस्तस्यां दुरितस्या पारं सुगन्धे एव शरदो वर्धमानस्तन्हे एमन्तान् शतमो वसन्तान् तदन्त इन्द्रो अग्निः साविता बृहस्पतिश्चदायुषां हविषाहार्षमेणम्
चामित्वा विषाजीवानायकमज्ञातयक्ष्मादुतराजयक्ष्मात् ग्राह्यजग्राह्यज्येतते नन्दस्या इन्द्राग्नि प्रमो मुक्तमेनं यदि क्षिता युज्यति वापरे एतो यदि मृत्योरन्तकन्नीत एव तमाह रामणिरुरोतरस्थातस्पार्शमेनं सदसा रदायां सहस्राक्षेण शतवीर्येण सताजूषा हविषाः आर्शमेनं इंद्रो यथेनं शरदो न याच्यते विश्वस्य दुरितस्यापारं सदन्तेव शरदो वर्धमानस्यतं हेमन्तान् शतमो वसन्तान् सदन्त इन्द्रो अग्निः साविता बृहस्पतिः सताजूषा हविषाः आर्शमेनं प्रवेशतं प्राणापानावनड्वाः विवव्रजं व्याहान्ययन्तमृत्यवो यानाहुरिताराञ्छदं इहेवस्तं प्राणापानो मापागातमितो युवं शरीरमस्याङ्गानि जरसे वहतं पुनः जरायीत्वा परीददामि जरायी निधूभामि त्वां जरात्वा भद्राणे स्थव्याहान्ययन्तमृत्यवो यानाहुरिताराञ्छदम् अभित्वा आजरिमाहितगामुक्षणामि वरज्वा यस्त्वा मृत्युरभ्यधत्तजायामानं सुपासया तन्ते सत्यस्य हस्ताभ्यामुदा मुञ्चद्बृहस्पतिः यहेव ध्रुवां निमीनो मिसालाङ्क्षेमे तिष्ठाति घृतमुक्षमाण तान्पाधाले सर्वा वीरा स्वीरा अरिष्टवीरा उपसञ्चारेम यहेव ध्रुवा प्रतिष्ठशाले स्वावति गोमाति सुनृता आवति ऊर्जस्वति घृतवाति पयस्वच्चुच्छ्रायस्व महते सौभागायां धरुण्याजाले वृच्छन्दा पूतिधान्याम् आत्वा वत्सोगा मेधा कुमार आधेनवस्सायमा स्पन्दामानाः इमां शालां सविता वायुरिन्द्रो बृहस्पतिर्निमीनोतु प्रजानन् वक्षन्तोद्गावरुतो घृतेन भगो नो राजानुकृषं तानोतु मानस्य पत्निचरणास्योना देवी देवेभिर्निमीतास्यग्रे तृणं वसा नासुमना असस्तमधास्मभ्यं सह वीरं रयिन्दाः अर्धेन स्थूणामधीरो हवंसोऽग्रो विराजन्नपावृङ्क्षशत्रूणां माते ऋषण्णपसत्तारो गृहाणां साले सतञ्जीवेम सरदः सर्वा वीराः एमाङ्कुमारस्तरुण आवत्सो जगाता सह एमां पारिश्रुतकुम्भ आदध्रः कलशे रघुः
पूर्णन्नारिप्रभारकुम्भमेतिं कृतस्य धारामृतेन सम्भूताम् इमां पात्रोणमृतेन समङ्धीष्टापूर्तमभिरक्षात्येनाम् इमा आपप्रभाराम्यक्ष्मायक्ष्मनाशानीः गृहाणपप्रसीदाम्यमृतेन सहाग्निनां यदसम्प्रयतिरहावनादताहते तस्मादानद्योः नामस्थदावो नामानिसिन्धवः यत्प्रेटीतावरुणेन तात्सीभं समवल्गत तदाप्नोदिन्द्रो वो यतीस्तस्मादापो अनुष्ठन अपकामं स्यन्दामान अवीवरदवोहिकम् इन्द्रो वश्यक्तिभृद्देवीस्तस्माद्वार्नामावोहितम् एको वो देवोऽप्यातिष्ठत्स्यन्दामाना यथावसम् उदानिषर्महीरिति तस्मादुदकमुच्यते आपो भद्राकृतमिदाप आजुरग्निटोमो बिभ्रत्याप इत्ताः तीव्रोरसो मधुवृजामरङ्गम आमा प्राणेन सह वर्चा सागन् आदित्पश्याम्यतवा शृणोम्यामाघोषो गच्छति वाङ्मा आसाम् मन्येभिजानो अमृतस्य तर्हि हिरण्यवर्णा अत्रोपञ्जदावाः इदं वा आपो हृदायमयं वत्सरूतावरीः इहेत्थमेताजक्वरीर्यत्रेदं वेसजामिवः संभोगोष्ठेन सुषदा संरय्या संसुभूत्याम् अहर्जातस्य यन्नामतेन आवस्सं सृजामसि संवत्सृजत्वर्यमासं बोषादं बृहस्पतिः समिन्द्रो जोधानञ्जयोमये पुष्यते यद्वसुं संजग्माना अभिभृशेरस्मिन् गोष्ठे कारेषणीः बिभ्राते स्तोमेव उपेतानाम् इहैव आवयेतानोः सुखे एव पुष्यताम् येवोदप्रजा आयध्वमयि संज्ञानामस्तवः एव शिवो गोष्ठो भ्रातदारिताके सम्भो गोष्ठेन सुषदासं रय्या संसुभूत्याम् अहर्जातस्य यन्नामतेन आवस्संसृजामसि संवत्सृजत्वर्यमासं पोषादं बृहस्पतिः समिन्द्रो जोधानञ्जयोमयि पुष्यते यद्वसु संजग्माना अभिभृशेरस्मिन् गोष्ठे कारीषणीः बिभ्राते सौम्यं मध्वानमेव उपेतानाम् इहैव आवयेतानेहो सखे एव पुष्यताम् इहैवोतप्रजा आयध्वमयि संज्ञानामस्तवः शुभो गोष्ठो भावतदारसाके एव पुष्यताम् इहैवोतप्रजा आयध्वमया आवस्संसृजामसि मया आगावो गोपादनाजध्वमयं वो गोष्ठ इह पोष इष्टुः रायस्फोटेन बहुला भवन्तिर्जीवा जीवन्ति रूपावस्तते माम् इन्द्रामहं वनिजं चोदयामि स न एतो पर एतानो अस्तु नुदन्नरादिं परिपन्थिनं स ईशं नुदन्नरादिं परिपन्थिनं मृगं स ईशानो धनदा अस्तु मह्यं ये पन्थानो बहवो देवयाना अन्तराद्या वा पृथिवी सञ्चरन्ति तेषामज्ञानं यदमो वहाय तस्मै मा देवा परिधत्तेह सर्वे ग्रीष्मो हेमन्तस्य शिरो वसन्तः शरद्वर्षास्तु तेनो दधाता इन्द्रामहं वनिजं चोदयामि स न एतो पर एतानो अस्तु नुदन्नरादिं परिपन्थिनं मृगं स ईशानो धनदास्तु मह्यं ये पन्थानो बहवो देवयानान्तराद्या वा पृथिवी सञ्चरन्ति ते माजशन्तां पयासा घृतेन यथा क्रीत्वा धनमाहराणि युद्धेनाग्नि इच्छमानो घृतेन जुहोमि हविजन्दरो सेफलाजां यावदेते ब्रह्माणा वन्दामान इमान् धियं सदसेयाय देवीम् इमामग्ने शरणं विमृढो नो यमध्वा नमगामदूरं शरणोऽस्तु प्रपणो विक्रयश्च प्रतिफलफलिनं मा कृणोतु इदं हविजं संविधानो दूरेधां शरणोऽस्तु दर्दमुत्थितं च येन धनेन प्रपणं चरामि धनेन देवाधनामिक्षमानः तस्मिन् इन्द्रोर्यमादाधातु तस्मिन् इन्द्रोर्यमादाधातु प्रजापादस्य पिता सोमो अग्निः उपत्वा नमासा वयं होतर्वैश्वानरस्तुमः तरप्रजास्वात्मजगोषु प्राणेषु जागृहि विश्वाहा ते सतमिद्भारे मा स्वायेव तिष्ठा ते जातवेदः प्रायस्फोटेन समिटावदन्तो माते अग्ने विश्वाहा ते सतमिद्भारे मा स्वायेव तिष्ठा ते जातवेदः प्रायस्फोटेन समिटावदन्तो माते अग्ने प्रतिवेदारिषामस्वाहा ॐ प्रातरग्निं प्रातरिन्द्रं हवामहे प्रातर्मित्रावरुणा प्रातरश्विना प्रातर्भगं भूषणं ब्रह्माणस्पतिं प्रातः सोमा मुदरुद्रं हावामहे प्रातर्जितं भगामुग्रं हावामहे वयं पुत्रमदीतेर्यो विधर्ता आध्रश्चिद्यं मन्यामानस्तरश्चिद्राजा आचिद्यं भगं भक्षीत्याह भगप्रणेतरभगसत्याराधो भगे मान्धियमुदा वाददन्नः भगप्रणो जनयगोभिरस्वैर्भगप्रणुभिर्नृवन्तस्याम
उतेदानीं भगवन्तस्यामोत प्रापित्वा उत मध्ये अह्नाम् उतोदितो भगवन् सूर्यस्य वयं देवानां समदौ स्याम भगा एव भगावाम् अस्तु देवस्तेन वयं भगवन्तस्याम तन्त्वा भगदर्व इज्जो हवीमिसनो भगपर एता भावेह समद्धरा योषसो नमन्तदधिक्रावे एव शुचाये पदायाम् अर्वाचीनं वा सविदं भगं मेर्धां वा श्वा वाजिन आवाहन्तु अश्वावतीर्गोमातीर्न उषासो वीरवाती सदा मुच्छन्तु भद्राः गृदन्तुः नाविश्वतप्रवीण यूयं पात स्वस्तिभिः सदा न स्वाहा सीरा इंजन्ति कवयो जुगावितन्वते पृथक् धीरा देवेषु सम्नजौ विनक्तसीरा विजुगाता नोदकुते यो नौ वपदेह बीजं विराजसृष्टिस्सभारासन्नो नेदीय इच्छृण्यः पक्वमायावन् लाङ्गालम्पवीरवत्सुसीमं सोमसत्सारु उदिद्वापदगामिं प्रस्थावद्रुतवाहानम् पीवारीञ्च प्रफर्यम् इन्द्रसीतां निगृह्णादतां पूषाभिरक्षतु चानपयस्वतीदुहामुत्तारामुत्तरां समाम् सुनं सुफलावितो दन्तभूमिं सुरङ्केनास अनोयन्तु वाहान् सुना आसीरा हविटा तोषामानासु पिप्पलावोटाधीकर्तमस्मै सुनं वाहा सुनन्नरः सुनङ्गोषदलाङ्गालम् सुनं वारत्रावध्यन्तां सुनमस्रामुदिङ्गया सुना आसीरेहस्मा मेदुषेत्थाम् यद्दिवि चक्रधुः पयस्ते नेमामुपासञ्चितं सीते वन्दामहे त्वार्वाची सुभगे भव घृतेन सीता मधुना समक्ता विश्वैर्देवैरणोमता मरुद्भिः सानः सीतेऽपि जासाभ्यावावृत्सोर्जस्वती घृतवत्पिन्वामान्न स्वाहा इमाङ्घानां योडाधिं विरुधां बलावत्तमां यया आसपत्नीं बाधाते यया आसं विन्दते पतिम् उत्तानपर्णे देवाजूते सहस्वती उत्तानपर्णे सुभागे देवाजूते सहस्वती सपत्नीं मे पराणुदपतिं मे केवालङ्कृधि न हि ते नामा जिग्राहनो अस्मिन् रामसे पतौ परामेव पारावतं सपत्नीं गमयामसि उत्ताराहमुत्तर उत्तरेदुत्ताराभ्यः अथ सपत्नीयाममाधारा साधाराभ्यः अहमस्तुतः मानाधो समागतातिः उभे सहस्वती भूत्ता सपत्नीं मे सहावहि अभिते एधां सह माना उपातेत्थां सहि ईयसे मामनुप्रते मनो वत्सङ्गौरी वधावतु पधावारी वधावतु संसीतम् इदं ब्रह्म संसीतं वीर्याहं बलं संसीतं क्षत्रमजरामस्ति जिष्णुं येषामस्मि पुरोहितः समहमेडां दाष्टुं स्यामि समोजो वीर्याहं बलपि पुष्यामि शत्रूणां बाहूननेन हविषाहं वेदेत्तद्युन्तामधारे भवन्तु येन सूर्यं भगवानं प्रतन्यान् कृणामि ब्रह्माणामित्रारुण्याय विश्वानां तीक्ष्णीयाङ्गपरसोरग्ने स्तीक्षुतारा उत इन्द्रस्य वज्रात् तीक्ष्णीयां गोयेषामस्मि पुरोहितः एतामहमाजोधासं चां दास्तं जुवीरं वर्धयामि एतां क्षत्रमजरामसु जिह्वे एतां जत्तं विश्वे वन्तु देवाः उद्धरेषन्तां भगवन्वाजीनान्यद्वीराणां धियातामेतघोषाः जग्घोषाः
ये पर्वादा स्तोमवृष्ठ आपा स्थानसीवारीः वादपर्जन्यादग्निस्ते कविजादा मसीतमन् अस्तिवर्चतं प्रातताम्रहज्जदादित्याय तन्वस्तं बभूव तत्सर्वेदमादुर्मज्जामेतद्दुष्टे देवात् अदिति सजोषाहं मित्रश्च वरुणश्चेन्द्रो रुद्रश्च चेततु देवासो विश्वधायस्ते माञ्जन्तु वर्चासं तेनास्ति वर्चासादं बभूव येन राजा तमस्येष्टप्स्वा अन्तः तेन देवा देवतामग्र आयन्ते नमा मध्यवर्चसाग्ने वर्चस्विनङ्गुण यत्ते वर्चो जातवेदो बृहद्भावच्चाहूतेः यावत्सूर्यस्तवच्च आसनश्च हस्तिनाः तावन्मेऽस्तिनवर्च आदत्तां पुष्कारस्तजां यावत्सहस्रप्रशस्तत्वं यावत्समस्ततेन तावत्समेत्तिन्द्रियं मह्यन्तस्ति वर्चसम् मृगाणां कृषदां तिष्ठावान् बभूवहि तस्य भगेन वर्चाधाभिषिञ्चामि मामहम् एनावेहद्बभूविधा ॐ सङ्कल्पमानं प्रकल्पमानमुपक्लृप्तं क्लृप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रकेतुप्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानाथपक्षुस्तपन्नभितपन् रोजनो रोजमानः शोभनः शोभमानः कल्याणः
सर्वामृता सर्वट्ठामानः सर्वाजामानोके एव ततो धत्तादाधारत्रीणि आयो धर्माणि प्रथमस्तसादतो वपुंशे पुरोणि धाश्रयोनं प्रथम आविवेशायो वाचमनोदिताञ्चिकेत यस्ते शोकाय तन्वं धृते चक्षरद्धिरण्यं सुजयो न स्वाहा अत्र आदधेते अमृता आनिणामास्मे वस्त्राणि विष एरायन्ताम् प्रेदेते प्रातरं पूर्व्यङ्गस्तदस्तद आतिष्ठन्तो अशर्यं कविश्चुरस्या मातरा आरिहाणे जाम्ये धुर्यं प्रतिमेरा एथां तदोषुते महत्प्रोधद्मन्नमः कविः काव्ये नाकृणोमि यत्संयञ्च आवभियन्त आवभिक्षामत्र महीरोधाजक्रे वा वृद्धे ते सप्तमर्यादा कवयस्तदक्षुस्तासामिदेकामभ्यं सुरोगात् आयोर्हस्कम्भ उपामस्य नीडे पथां विसर्गे धरुणेषु दस्थौ उतामृता सर्वृता येमि गृण्वन्नसूरात्मा तन्वास्तत्सुमद्गुः उत वा शक्रोरत्नं दधाच्योर्जया वा यत्सजातेह विर्दाः उत पुत्रः पितरं क्षत्रमीडे ज्येष्ठं मर्यादामह्वयन् स्वस्तजे दर्शन्नता वारुणजास्ते विष्ठा आवरव्रातदकृणभोवपुंषि अर्धमर्धेन पजासावृणक्षड्ढेन सुष्मवर्धते अमुर अविं वृधामजग्मिजं सखायं वरोणं पुत्रमदित्या ईशीरं कविसस्तान्यस्मै वपुंष्वचामरोदासी सत्यवाचा तदिदा च भवानेषु ज्येष्ठं तुतो यज्ञ उग्रस्वेषण्णः सद्यो यज्ञानो निरीणात् शत्रुरनुचिते एनं वदन्ति विस्त ऊमाः वावृधानस्य वासा भूर्यो ओजाश्चतुर्दासाय भियसं दधाति अव्यानच्च व्यनच्च सन्ते एनवन्तः प्रभूता मदेषु त्वे कृतमपि भृञ्जन्ति भूरिद्विर्यदेते त्रिर्भवन्त्यूमाः स्वादो स्वादीयस्वादुना सृजासमदस्सु मधु मधुनाभियोधीः यदि चिन्नत्वाधनाजयं तं रणे रणे अनुमदन्ति विप्राः ओजीयस्सुष्मन् स्थिरमातानुष्वां मात्वा आदबन्धुरेव आसक्कशोकाः त्वया वयं सा आसद्महे रणेषु प्रपश्यन्त युधेन्यानि भूरिं चोदयामित आयुधावचोभिस्तन्ते जजामि ब्रह्माणा वजांसि निददाधिदेवारे परे च यस्मिन्ना विधावा साधुरोणे आस्थापयतमातरं जिगत्नुमता इन्वतगर्वाराणि भूरि स्तुष्टवक्ष्मन् गुरुवत्मानं समद्भुवाण मिनताममाप्तमाप्त्यानाम् आदर्शदशवासा भूर्यो ओजा प्रचक्षति प्रतिमानं पृथिव्याः इमा ब्रह्मा बृहद्देव कृणवदिन्द्राय सोषमग्र्यस्वरशाः महो गोत्रस्य क्षयति स्वराजातुरश्चिद्विश्वा मरणभत्तपस्वान्येवारोगञ्चास्रावञ्चान्तस्तिष्ठतु मुञ्च इति ॐ पूर्णाहुतिमुत्तमाञ्जुहोति सर्वं वै पूर्णाहुतिः सर्वमेवाप्नोति अधो इयं वै पूर्णाहुतिः अस्यामेव प्रतिष्ठति ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् स्वाहा
ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि। हरे वेङ्कटेश प्रसीद प्रसीद। प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ।